त्रिपुरोपनिषत् वों वाङ्मे मनसि प्रतिष्ठिता मनो मे वाचि प्रतिष्ठितम् आविराविर्मयेधि वेदस्य मनि स्तः श्रुतं मे मा प्रहासिः अनेनाधीतेनाहोरात्रान् सन्दधामि कृतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्तिः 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 तिस्रः पुरा श्रीपथा विश्वचर्षणा अत्रा कथा अक्षराः सन्निविष्टाः अधिष्ठायै नाम जरा पुराणि महत्तरा महिमा देवतानां नवयोनिर्नवचक्राणि दीधिरे नवैव योगा नवयोगिन्यश्च नवानां चक्रे अधिनाथास्यो नवमुद्रा नवभद्रामहीना एका सा आसीत् प्रथमा सानवासी दासोनविंशदासोनत्रिंशत् चत्वारिंशदध तिस्रः समिधा वसतीरिव मातरो माविशन्तु ऊर्ध्वज्वलज्ज्वलनं ज्योतिरग्रेतमो वै तिरश्चीनमजरं तद्रजोऽभूत् आनन्दनं मोदनं ज्योतिरिन्द्रो रेताभुवै मण्डला मण्डयन्ति तिस्रश्चरेका सदनानि भूमिस्त्रिविष्टपा स्त्रिगुणास्त्रिप्रकाराः एतत्पुरं पूरकं पूरकानामत्र प्रथते मदनो मदन्या मदन्ति कामानि नीमङ्गला मङ्गला च सुभगा च सा सुन्दरी सिद्धिमत्ता लज्जामतिस्तुष्टिरिष्टा च पुष्टा लक्ष्मीरुमाललितालालपन्ती मां विज्ञायसुधया मदन्ति परिसृता तर्पयन्तः स्वपीठं नाकस्य पृष्ठे महतो वसन्ति परं धाम त्रैपुरं चाविसन्ति कामो योनिः कमला वज्रपाणिर्गुहाहसा मातरिष्वप्रवीन्द्रः पुनर्गुहासकलामायया च पुरुश्चेशा विश्वमातादिविद्या षष्ठं सप्तममदवह्निसारथिमस्या मूलत्रिक्रमादेशयन्तः कथ्यं कविं कल्पकं काममीशं अमृतत्वं भजन्ते त्रिविष्टपं त्रिमुखं विश्वमातुर्नवरेकास्वरमध्यं दलीले बृहतिधीरः पप्पश्चादिनित्या सा षोडशी पुरमध्यं बिभर्ति द्वामण्डलाद्वास्तनाबिम्बमेकं मुखं चाधश्रीणि कामीं कलां काम्यरूपां विदित्वा नरो जायते कामरूपश्च काम्यः परिश्रुतं जुषमाद्यं फलं च भक्तानि योनि सुपरिष्कृतानि निवेदयन् देवतायै महत्यै स्वात्मीकृत्य सुकृति शून्य वसीतया विश्वचर्षण पासन प्रतिबध्नाभी काशु पंचबीर्धनुषा विद्यादिशक्तिरुना विश्वजनिया भग शक्तिर्भगवान्मयी स उपदाता हौभगा समप्रधानौ समसत्त्वौ समोजौ तयोः शक्तिरजराविश्वयोनिः परिसृता हविषा पाविते प्रंसकोचे गलिते वै मनस्कः सर्वः सर्वस्य जगतो विधाता धर्ता हर्ता विश्वरूपत्वमेति इयं महोपनिषत्त्रिपुरा या यामक्षरं परमे गिर्भिरिट्टे हे शर्ग्यजुःपरमेतच्च सामी वायमधर्वेयमन्या च विद्याम् ॐ ह्रीं ॐ ह्रीं इत्युपनिषत् ं वाङ्मे मनसि प्रतिष्ठिता मनो मे वाचि प्रतिष्ठितम् आविराविर्मयेथि वेदस्य मनी स्तः श्रुतं मे मा प्रहासिः अनेनाधीतेनाहोरात्रान् सन्दधामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्तिः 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 इति सम्पूर्णम्